ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीय मामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव
बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात्। ॐ
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात् ॐ ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ ॐ त्र्यम्बकं यजामहिं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्।
ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहेम्
sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om om triambakam yajamahim sugandhim pushti vardhanam urvarukumev bandhanan mrityor mokshiyam amritat om